ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवती वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धिनि नमः रुन्धे रुन्धिनि नमः जम्भे जम्भिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धसक्चुर्मुखगतिजिह्वा स्तम्भनं कुरु कुरु शीघ्रं वस्यम् ऐं ग्लौं टः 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 हुं अस्त्राय फट्। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवती वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धिनि नमः रुन्धे रुन्धिनि नमः जम्भे जम्भिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धसक्चुर्मुखगतिजिह्वा स्तम्भनं कुरु कुरु शीघ्रं वस्यम् ऐं ग्लौं टः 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 हुं अस्त्राय फट्। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवती वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धिनि नमः रुन्धे रुन्धिनि नमः जम्भे जम्भिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धसक्चुर्मुखगतिजिह्वा स्तम्भनं कुरु कुरु शीघ्रं वस्यम् ऐं ग्लौं टः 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 हुं अस्त्राय फट्। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवती वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धिनि नमः रुन्धे रुन्धिनि नमः जम्भे जम्भिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः
सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धसक्चुर्मुखगतिजिह्वा स्तम्भनं कुरु कुरु शीघ्रं वस्यम् ऐं ग्लौं टः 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 हुं अस्त्राय फट्। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवती वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धिनि नमः रुन्धे रुन्धिनि नमः जम्भे जम्भिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धसक्चुर्मुखगतिजिह्वा स्तम्भनं कुरु कुरु शीघ्रं वस्यम् ऐं ग्लौं टः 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 हुं अस्त्राय फट्। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवती वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धिनि नमः रुन्धे रुन्धिनि नमः जम्भे जम्भिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धसक्चुर्मुखगतिजिह्वा स्तम्भनं कुरु कुरु शीघ्रं वस्यम् ऐं ग्लौं टः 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 हुं अस्त्राय फट्। ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवती वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धिनि नमः रुन्धे रुन्धिनि नमः जम्भे जम्भिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धसक्चुर्मुखगतिजिह्वा स्तम्भनं कुरु कुरु शीघ्रं वस्यम् ऐं ग्लौं टः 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 हुं अस्त्राय फट्। ॐ ऐं
नमो भगवती वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धिनि नमः रुन्धे रुन्धिनि नमः जम्भे जम्भिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धसक्चुर्मुखगतिजिह्वा स्तम्भनं कुरु कुरु शीघ्रं वस्यम् ऐं ग्लौं टः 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 हुं अस्त्राय फट् ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवती वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धिनि नमः रुन्धे रुन्धिनि नमः जम्भे जम्भिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धसक्चुर्मुखगतिजिह्वा स्तम्भनं कुरु कुरु शीघ्रं वस्यम् ऐं ग्लौं टः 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 हुं अस्त्राय फट् ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवती वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धिनि नमः रुन्धे रुन्धिनि नमः जम्भे जम्भिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धसक्चुर्मुखगतिजिह्वा स्तम्भनं कुरु कुरु शीघ्रं वस्यम् ऐं ग्लौं टः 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 हुं अस्त्राय फट् ॐ ऐं ह्रीं श्रीं ऐं ग्लौं ऐं नमो भगवती वार्ताळि वार्ताळि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्धिनि नमः रुन्धे रुन्धिनि नमः जम्भे जम्भिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां
सर्ववाक्सिद्धसक्चुर्मुखगतिजिह्वा स्तम्भनं कुरु कुरु शीघ्रं वस्यम् ऐं ग्लौं टः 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 हुं अस्त्राय फट्